ओदनो विषवान्सान्द्रो यात्यविस्राव्यतामिव चिरेण पच्यते पक्वो भवेत् पर्यूषितोपमः मयूरकण्ठतुल्योष्मा मोहमूर्च्छाप्रसेककृत् हीयते वर्णगन्धाद्यैः क्लिद्यते चन्द्रिकाचितः व्यञ्जनानि आशुशुष्यन्ति ध्यामक्वाथानि तत्र च हीनातिरिक्तां विकृतां छाया दृश्यते नैव वा फेनोर्ध्वराजिसीमन्त तन्तुबुद्बुदसम्भवः विच्छिन्नविरसारागः खाण्डवः शाकमामिषम् नीलाराजिरसे ताम्रा क्षीरे दधनि दृश्यते शावापीता सिता तक्रे घृते पानीयसन्निभा मस्तुनी स्यात् कपोताभा राजी कृष्णातुशोदके काली मद्याम्भसो क्षौद्रे हरितैले अर्णोपमा विशदः शावशुष्कास्यो विलक्षो वीक्षते दिशः स्वेदव्यपथुमान्त्रस्तो भीतस्खलति जृम्भते प्राप्यान्नं स विषं तु अग्निः एकावर्तः स्फुरत्यति शिखिकण्ठाबधूमार्चिः अनर्चिवा उग्रगन्धवान् म्रियन्ते मक्षिका प्राश्य काकक्षामस्वरो भवेत् उत्क्रोशन्ति च दृष्ट्वैतत् शुकदात्यूह सारिकः हंसः प्रस्खलति ग्रानी जीवजीवस्य जायते चकोरस्य अक्ष्यवैराग्यं क्रौञ्चस्य स्यान्मदोदयः कपोतपरभृद्दक्ष चक्रवाकाजहत्यसुन् उद्वेगं याति मार्जारः शकृन्मुञ्चति वानरः हृष्येतमयूरस्तद्दृष्ट्या मन्दतेजो भवेद्विषम् इत्यन्नं विषवज्ञात्वा त्यजेदेवं प्रयत्नतः यथा तेन विपद्येरन् अपि न क्षुद्रजन्तवः स्पृष्टे तु कण्डुदाहोषा ज्वरार्ती स्फोटसुप्तयः नखरोमच्युतिशोफः सेकाद्या विषनाशनः शस्तास्तत्र प्रलेपाश्च सेव्यचन्दनपद्मकैः ससोमवल्कतालीस पत्रकुष्ठामृतानतैः लालाजिह्वौष्ठयोर्जाड्यम् उषाचिंचिमायनं दन्तहर्षारसाज्ञत्वं हनुस्तम्भः च वक्त्रगे सेव्याद्दैः तत्र गण्डूषः सर्वं च विषजित्हितम् आमाशयगते स्वेद मूर्च्छाध्मानमदभ्रमः रोमहर्षो वमिर्दाः चक्षुः हृदयरोदनं बिन्दुभिश्चाचयोः अङ्गानां पक्वाशयगते पुनः अनेकवर्णं वमति मूत्रयति अतिसार्यते तन्द्राकृशत्वं पाण्डुत्वम् उदरं बलसंक्षयः तयोर्वान्तविरिक्तस्य हरिद्रे कटभिं गुडं सिन्धुवारितनिष्पाव बाष्पिका शतपर्विकः तण्डुलीयकमूलानि कुक्कुटाण्डम् अवल्गुजं नावनाञ्जनपानेषु योजयेत् विषशान्तये विषभुक्ताय दद्याच्च शुद्धायोर्ध्वमदस्तथा
सूक्ष्मं ताम्ररजः काले सक्षौद्रं हृद्विशोधनं शुद्धे हृदि ततः शाणं हेमचूर्णस्य दापयेत् न सज्जते हेमपाङ्गे पद्मपत्रे अन्बुवद्विषं जायते विपुलं चायुः गरेप्येष विधिस्मृतः